अखंडे सच्चिदानन्दे निर्विकल्पैक रूपिणि स्थिते द्वितीय भावेस्मिन् कथं पूजा विधीयते पूर्णस्य वाहनं कुत्रा सर्वाधारस्य चसनां स्वच्छस्य पाद्यम अर्घ्यं च शुद्धस्य च मनं कुतः निर्मलस्य कुतः स्नानं वस्त्रं विश्वोदरस्य च अगोत्रस्य त्व वर्णस्य कुतः निर्लेपस्य कुतो गंधः पुष्पं निर्वासनस्य च निर्विशेषस्य का मूषाकोलङ्कारो निराकृतेः निरञ्जनस्य सर्वसाक्षिणः निजानन्दैकतृप्तस्य नैवेद्यङ्किं भवेदिह विश्वानन्दैतस्तस्यान्ताम्बूलं प्रकल्पते स्वयं प्रकाशचिद्रूपो यो सावरकादिभासकाः प्रदक्षिणा ह्यनन्तस्या यद्वयस्य कुतो नतिः वेदवाक्यैरवेद्यस्य कुतस्तोत्रं विधीयते स्वयं प्रकाशमानस्य कुतो नीराञ्जनं विभोः अन्तर्बहिश्च पूर्णस्य कथमुदवासनं भवेत् एवमेव परा पूजा सर्वावस्था सर्वदा एकबुद्ध्या तु देवेशे विधेया ब्रह्मवित्तमैः